ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే పంచవింశం దశకం నరసింహ అవతారః వర్ణనం. स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वा यं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽपि अम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किं भीषणम् एतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोमविकसद् वर्ष्मा समाजृम्भताः तप्तस्वर्णसवर्णघूर्णदति रूक्षाक्षं सटाकेसर प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयात्तवेदं वपुः व्यात्तव्याप्तमहादरीसखमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमानसुमहा दंष्ट्रायुगोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुं ह्रस्वस्थवीयस्तर ग्रीवं पीवरदोषतोद्गतनखक्रूरांशुदूरोल्बणं व्योमोल्लङ्घि घनाघनोपम घनप्रध्वाननिर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृताः दोर्भ्यां पृतुभ्याममुं वीरो निर्गलितोऽथ खड्गपलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो भ्राम्यन्तं दिदिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगलद् रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभम् इद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्चवासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधाः स्तोत्रैरतोद्गायतः तस्या कामधियोऽपि ते निथवरं लोकाय चानुग्रहम् एवं नाटित रौद्रचेष्टितविभो शीतापनीयाभिद श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोल्लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्. ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే పంచవింశం దశకం సమాప్తం.